श्रीमान वें कटनाथार्य कवितार कीकके सरी वेदांताचार यवर्यो में सन्निधत्तम सदा हृदि अथा समाक्ष्य पद्धति वंदे विष्णु पदा सक्तम् तम्रशिंता अन्चापादुकाम् यथा अर्था शठजित संगना मचिता विजया द्रमिडोपनिषन्निवेशशून्यान् अपि लक्ष्मीरमणाय रोचयिष्यन् ध्रुवमाविशति स्म पादुकात्मा शठकोपस्वयमेव माननीयः नियतं मणिपादुके दधानः समुनिस्ते मुनिस्ते शठकोप पदुपाश्रितपादजातवंशप्रतिपत्त्यै परमातता मुनिना मणिपादुके त्वया च प्रथिताभ्यां षठकोपसंज्ञयैव द्वितयं सकलोपजीव्यमासीत् प्रथमेन श्रुतिरन्यतस्तदर्थः आकर्ण्यकर्णामृतमात्मवन्तः गाथा सहस्रं षकोपसूरेः मञ्जुप्रणादां मणिपादुके त्वां तदेकनामानमनुस्मरन्ति यः सप्तपर्वव्यवधानतुङ्गां शेषत्वकाष्ट भजन्मुरारेः तस्यापि नामोद्वहना त्वयासौ लघुकृतोऽभूच्छठकोपसूरिः शय्यात्मना मधुरिपोरसिशेषभूता पादाश्रयेण ना च पुनर्द्विगुणीकृतं तत् भूयोऽपि भागवत शेषतया तदेव व्यङ्क्तुं पदवनिषठारि पदं बिभर्षि पद्येन देविषठकोपमुनिस्तवासीत् तस्यापि नाम वहनान्मणिपादुके त्वं शेषी बभूवयुवयोरपि शेषशायी शेषं त्वशेषमपि शेषपदे स्थितं वः विन्ध्यस्तं भदविहत गतेर्विश्वगाचान्तसिन्धोः कुम्भीसूनोरसुरकबलग्रासिनः स्वैरभाषा नित्यं जाता शठरिपुतनोर्निष्पतन्ती मुखात्ते प्राचीनानां श्रुतिपरिषदां पादुके पूर्वगण्या शठकोप इति समाख्या तव पादुके युक्ता सूते सहस्रमेवं सूक्तीः स्वयमेव यन्मया भवती शठकोप इति समाख्या अवरङ्गधुरीणपादुके युक्ता सूते सहस्रमेवं सूक्तीः स्वयमेव यन्मया भवति इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे समाख्यापद्धतिः द्वितीया कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः